वरसिद्धिरस्तु शुक्लां वरदरं विष्णुं शवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य वरदवक्त्राद्याः वारहत्याः वरश्रुतं विघ्नं विघ्नदुरागं विश्वक्षेणं तमास्मै तदेव लग्नं तदेव धारावलं चन्द्रवलं तदेवाहमिष्यावलं देवलं तदेव लग्नादकस्यास्तम्भोत्तमायाः श्रीलक्ष्मीनारसिंहस्वामिनः प्रीत्यर्थं श्रीमान् श्रीमदाजमान्याः यमानस्य गोत्रोत्पार्वतीशं शर्मनामधेयस्य सुभद्रानाम्याः गङ्गाधरशर्मनामधेयस्य रमकान्तायाः नमो नारसिंहाय वज्रनमस्ताय वज्रणे वज्रदेहाय वज्राय नमो वज्रणकाय च वासुदेवाय वन्द्याय वरदाय महात्मने अरथावय अस्ताय वराय वररूपिणे वरेण्याय वरिष्ठाय श्रीवराय नमो नमः लक्ष्मीनारसिंहस्वामिदेवताभ्यो नमः तदे विष्णोर्यः परमं पदं स्वामी नमः तदावनद्वारलेखनं करोमि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वासुपर्णो सरितो सखाय समानं वृक्षं वरेहस्पदाते अयोरण्यभ्युत्पादन्वाभ्यस्पृष्टं मन्य अभिजाकसीते विखण्डूष आचमनीयं करोमि